द्विश्याम्यायुषो न मत्या तथा जीवः पितमद्य प्रमुक्तः केतन् कृण्वन्न केतवेपेशो मर्या अपेशसे समषद्विरजा यथाः ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनागृद्रानागस्वदितिर्वनानागं सोमः पवित्रमत्येतिरेभन् सचित्रचित्रं चिरन्तमस्मै चित्रक्षत्रचित्रतमं वयोधाम् चंद्रं रयिं परवीरं बृहन्तं चंद्रचंद्राभिर्गुणते युवस्व ओम अपैतु मृत्युरमृतन्न आगन्वैवस्वतो न अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्येयतागं रयिः सजतान्नश्च चेपतिः परं मृत्यो अनुपरे हि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागं रीरिषमोतवीरान् वातं प्राणं मनसान्वारभामहे प्रजापतियो भवनस्य गोपाः स न मृत्याश्रायतां पात्वगं हसजोग्जेवा जरामशेमहे अमुत्र भूयाददयद्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्योहता मृत्युमस्मिन् हरिगं हरन्तमनुयन्ति देवा विश्वस्येषानं वृषभं मतीनां ब्रह्मस्वरूपमनुमेदमागादयनं मा विवधीर्विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्वादिमृत्युं तराम्यहम् माच्छिद मृत्यो मावधीर्मा मे बलं विवृहो मा प्रमोषेः प्रजां मामे रीरिष आयुरुग्ररुचक्षसन्त्वा हविषा विधेमा मान महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वदेः पितरं मोत मातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयज्ञस्यावपतयोरयीनाम् एकमिषे विष्णुस्त्वान्वेतो लक्ष्मीशो भुवनत्रये निवसतो देवान् मनुष्योरगान् संस्थातं करुणानिधे करुणया मार्ताण्डवंशेययो कौसल्यानि जगर्भसम्भवृते जन्मन्यसाधारणे जातः श्रीरघुनायकस्य जननं देयादिदं मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायण ध्यान सावधाना वैदेहे वदनाभिलाषणयुतं कामं सकामं कृतम् विख्यातं भुवनत्रये हरधनुर्भग्नीकृतं लीलया विश्वामित्रपराशरादिमुनिभिः सत्सन्निधानाञ्चितं सीताराघवयोर्विवाहसमये देयादिदं मङ्गलम् सुलग्नाः सावधाना सुमुहूर्ताः सावधाना श्रीलक्ष्मीनारायण ध्यान सावधाना
ఆంధ్ర పెట్టేస్తా నారాయణ స్వామి దేవత సాయినాథ్ జీ